ॐ अथ श्री शिवसहस्रनामस्तोत्रम् वन्दे बोधमयं नित्यं गुरुं शङ्कररूपिणम् यमाश्रितो हि वक्रोऽपि चन्द्रः सर्वत्र वन्द्यते। ॐ स्थिरहस्ताणुः प्रभुर्भीमः प्रवरो वरदो वरः सर्वात्मा सर्वविख्यातः सर्वः सर्वकरो भवः जटी चर्मी शिखी खड्गी सर्वाङ्गः सर्वभावनः हरश्च हरिणाक्षश्च सर्वभूतहरः प्रभुः प्रवृत्तिश्च निवृत्तिश्च नियतः शाश्वतो ध्रुवः श्मशानिवासी भगवान् खचरो गोचरोर्दनः अभिवाद्यो महाकर्मा तपस्वी भूतभावनः उन्मत्तवेश प्रच्छन्नः सर्वलोक प्रजापतिः महारूपो महाकायो वृषरूपो महायशाः महात्मा सर्वभूतात्मा विश्वरूपो महाहनुः लोकपालोऽन्तर्हितात्मा प्रसादो भयगर्दभिः पवित्रं च महाशैव नियमो नियमाश्रितः सर्वकर्मा स्वयंभूत आदिरादिकरो निधिः सहस्राक्षो विशालाक्षः सोमो नक्षत्रसाधकः चन्द्रः सूर्यः शनी केतुर्ग्रहो ग्रहपतिर्वरः अत्रिरत्र्या नमस्कर्ता मृगबाणार्पणो नघः महातपा घोरतपा अदीनोदीनसाधकः संवत्सरकरो मन्त्रः प्रमाणं परमं तपः योगी योज्यो महावीजो महारीता महाबलः सुवर्णरेताः सर्वज्ञः सुबीजो बीजवाहनः दशबाहुस्त्वनिमिषो नीलकण्ठ उमापतिः विश्वरूपः स्वयं श्रेष्ठो बलवीरो बलो गणः गणकर्ता गणपतिर्दिग्वासाः काम एव च मन्त्रवित् परमो मन्त्रः सर्वभावकरो हरः कमण्डलोधरो धन्वी बाणहस्तः कपालवान् अशनीशतघ्री खड्गी पट्टिशीर्षायुधी महान् स्रुवहस्तः सुरूपश्च तेजस्तेजस्करो निधिः उष्णीषी च सुवक्त्रश्च उदग्रो विनतस्तथा दीर्घश्च हरिकेशश्च सुतीर्थः कृष्ण एव च श्रृगालरूपः सिद्धार्थो मुण्डः सर्वशुभङ्करः अजश्च बहुरूपश्च गन्धधारी कपर्दबी ऊर्ध्वरेता ऊर्ध्वलिङ्ग ऊर्ध्वशायी नभः स्तनः त्रिजटी चीरवासाश्च रुद्रः सेनापतिर्विभुः अहश्चरो नक्तञ्चरस्तिग्ममन्युः सुवर्चसः गजः दैत्यः कालो लोकधाता गुणाकरः सिंहशार्दूलरूपश्च आर्द्रचर्माम्बरावृतः कालयोगी महानादः सर्वकामश्चतुष्पथः निशाचरः प्रेतचारी भूतचारी महेश्वरः बहुभूतो बहुधरः स्वरभानुरमितो गतिः नित्यप्रियो नित्यनर्तो नर्तकः सर्वलालसः घोरो महातपाः पाशो नित्यो गिरिरुहो नभः सहस्रहस्तो विजयो व्यवसायो ह्यतन्द्रितः अधर्षणो धर्षणात्मा यज्ञः कामनाशकः दक्षयागापहारी च सुसहो मध्यमस्तथा तेजोपहारी बलः मुदितोऽर्थो जितो वरः गम्भीरघोषा गम्भीरो गम्भीर बलवाहनः न्यग्रोधरूपो न्यग्रोधो भिक्षत्पर्णस्थितिर्विभुः सुतीक्ष्णदशनश्चैव महाकायो महाननः विश्वक्सेनो हरिर्यज्ञः संयुगापीडवाहनः तीक्ष्णतापश्च हर्यश्वः सहायः कर्मकालवित् विष्णुप्रसारितो यज्ञः समुद्रो वडवामुखः हुताशनसहायश्च प्रशान्तात्मा हुताशनः उग्रतेजा महातेजा जन्यो विजयकालवित् ज्योतिषामयनं सिद्धिः सर्वविग्रह एव च शिखी मुण्डी जटी ज्वाली मूर्तिजो मूर्धुगो बली वेणवी प्रणवी ताली खली कालकटङ्ककटः नक्षत्रविग्रहमतिर्गुणबुद्धिर्लयोगमः प्रजापतिर्विश्वबाहुर्विभागः सर्वगोमुखः विमोचनः सुसरणो हिरण्यकवचोद्भवः
मेढ्रजो बलचारी च महीचारी श्रुतस्तथा सर्वतूर्यनिनादी च सर्वतोद्य परिग्रहः व्यालरूपो गुहावासी गुहो माली तरंगवित् त्रिदशस्त्रीकालधिकर्म सर्वबंध विमोचनः बंधनस्त्व सुरेन्द्राणां युधि शत्रुविनाशनः सांख्यप्रसादो दुर्वासाः सर्वसाधु निषेवितः स्कंदनो विभागज्ञो अतुल्यो यज्ञ भागवित् सर्ववासः सर्वचारी दुर्वासा वासवोमरः हैमो हेमकरो यज्ञः सर्वधारी धरोत्तमः लोहिताक्षो महाक्षश्च विजयाक्षो विशारदः संग्रहो निग्रहकर्ता सर्पचीरनिवासनः मुख्यो मुख्यश्च देहश्च काहलिः सर्वकामदः सर्वकाशप्रसादश्च सुबलो बलरूपधृत् सर्वकामवरश्चैव सर्वदः सर्वतोमुखः आकाशादिर्विरूपश्च निपातीह्यवशः खगः रौद्ररूपोऽंशुरादित्यो बहुरश्मिः सुवर्चसी वसुवेगो महावेगो मनोवेगो निशाचरः सर्ववासी श्रियावासी उपदेशकरोकरः मुनिरात्मनिरालोकः संभग्नश्च सहस्रदः पक्षी च पक्षरूपश्च अतिदीप्तो विशाम्पतिः उन्मादो मदनः कामो ह्यवश्वत्थोऽर्थकरो यशः वामदेवश्च वामश्च प्रागदक्षिणश्च वामनः सिद्धयोगी महर्षिश्च सिद्धार्थः सिद्धसाधकः भिक्षुश्च भिक्षुरूपश्च विपणो मृदुरव्ययः महासेनो विशाखश्च षष्टिभागो गवाम्पतिः वज्रहस्तश्च विशकम्भी चमूस्तम्भन एव च वृत्तावृत्तकरस्थालो मधुर्मधुकलोचनः वाचस्पत्यो वाजसनो नित्यमाश्रममोजितः ब्रह्मचारी लोकचारी सर्वचारी विचारविद ईशान ईश्वरः कालो निशाचारी पिनाकवान् निमित्तस्थो निमित्तिञ्च नन्दिर्नन्दिकरो हरिः नन्दीश्वरश्च नन्दी च नन्दनो नन्दिवर्धनः भगः निहन्ता च कालो ब्रह्मा पितामहः चतुर्मुखो महालिङ्गश्चानुलिङ्गस्तथैव च लिङ्गाध्यक्षः सुराध्यक्षो योगाध्यक्षो युगावहः बीजाध्यक्षो बीजकर्ता अव्यात्मानुगतो बलः इतिहासः सकल्पश्च गौतमोऽथ निशाकरः दम्भो ह्यदम्भो विवैदम्भो वश्यो वशकरः कलिः लोककर्ता पशुपतिर्महाकर्ता ह्यनौषधः अक्षरं परमं ब्रह्म बलवच्छक्र एव च नीतिर्ह्यनीतिः शुद्धात्मा शुद्धो मान्यो गतागतः बहुप्रसादः सुस्वप्नो दर्पणोऽथत्वमित्रजित् वेदकारो मन्त्रकारो विद्वान् समरमर्दनः महामेघनिवासी च महाघोरो वशीकरः अग्निर्ज्वालो महाज्वालो अतिधूम्रो हुतो हविः वृषणः शङ्करो नित्यं वर्तस्वी धूमकेतनः नीलस्तथाङ्गुलब्धश्च शोभनो निरवग्रहः स्वस्तिधा स्वस्तिभावश्च भागी भागकरो लघुः उत्सङ्गश्च महाङ्गश्च महागर्भपरायणः कृष्णवर्णः सुवर्णश्च इन्द्रियं सर्वदेहिनां महापादो महाहस्तो महाकायो महायशाः महामूर्धा महामात्रो महानेत्रो निशालयः महान्तको महाकर्णो महोष्टश्च महाहनुः महानासो महाकम्बुर्महाग्रीवः श्मशानभाग महावक्षा महोरस्को ह्यन्तरात्मा मृगालयः लम्बनो लम्बितोष्ठश्च महामायः पयोनिधिः महादन्तो महादष्ट्रो महाजिह्वो महामुखः महानखो महारोमा महाकेशो महाजटः प्रसन्नश्च प्रसादश्च प्रत्ययो गिरिसाधनः स्नेहनो स्नेहनश्चैव अजितश्च महामुनिः वीक्षाकारो वीक्षकेतुरनलो वायुवाहनः गण्डली मेरुधामा च देवाधिपतिरेव च अथर्वशीर्षः सामास्य दिक्सहस्रामितेक्षणः यजुःपादभुजो गुह्यः प्रकाशो जङ्गमस्तथा अमोघार्थः प्रसादश्च अभिगम्यः सुदर्शनः उपकारः प्रियः सर्वः कनकः काञ्चनच्छविः नाभिर्नन्दिकरो भावः पुष्करस्थपतिः स्थिरः
द्वादशस्त्रासनश्चाद्यो यज्ञो यज्ञसमाहितः नक्तं कलिश्च कालश्च मकरः कालपूजितः सगणो गणकारश्च भूतवाहनसारथिः भस्मशयो भस्मगोप्ता भस्मभूतस्तरुद्गणः लोकपालस्तथा लोको महात्मा सर्वपूजितः शुक्लस्त्रिशुक्लसम्पन्नः शुचिर्भूतनिषेवितः आश्रमस्थः क्रियावस्थो विश्वकर्मा मतिर्वरः विशालशाखस्ताम्रोष्ठो ह्यम्बुजालः सुनिश्चितः कपिलः कविशः शुक्ल आयुश्चैवी परोपरः गन्धर्वो ह्यतिस्तारक्ष्यः सुविज्ञेयः सुशारदः परश्वधायुधो देव अनुकारी सुबान्धवः तुम्बवीणो महाक्रोध ऊर्ध्वरेता जलेशयः उग्रो वशङ्करो वंशनादो ह्यनिन्दितः सर्वाङ्गरूपो मायावी सुहृदो ह्यनिलोनलः बन्धनो बन्धकर्ता च सुबन्धा विमोचनः स्वयज्ञानिः स कामारिर्महादष्ट्रो महायुधः बहुधा निन्दितः शर्वः शङ्करः शङ्करोधनः अमरेषु महादेवो विश्वदेवः सुदारिः आयुर्भुन्यो नीलाभश्च चैकितानो हविस्तथा अजैकपाच्चकापालेति शङ्कुरजितः शिवः धन्वन्तरिर्धूमकेतुः सुगन्धो वैश्रवणस्तथा धाता चक्रश्च विष्णुश्च मित्रस्त्वष्टा ध्रुवोधरः प्रभावः सर्वगो वायुर्यमा सविता रविः कुशङ्कुश्च विधाता च मान्धाता भूतभावनः विभुर्वर्णा विभावी च सर्वकामगुणावहः पद्मनाभो महागर्भश्चन्द्रवक्त्रो निलोनलः बलवांशोपशान्तश्च पुराणः पुण्यचञ्चुरी कुरुकर्ता कुरुवासी कुरुभूतो गुणौषधः सर्वाशयो दर्भचारी सर्वेषां प्राणिनां पतिः सर्वदेवः सुखासक्तः सदसत्सर्वरत्नविद कैलासगिरिवासी च हिमवद्गिरिसंश्रियः कूलहारी कूलकर्ता बहुविद्यो बहुप्रदः वणिजो वर्धकी वृक्षो बकुलश्चन्दनश्छदः सारग्रीवो महाजत्रुरलोलश्च महौषधः सिद्धार्थकारी सिद्धार्थश्छन्दो व्याकरणोत्तरः सिंहनादः सिंहदष्ट्रः सिंहगः सिंहवाहनः प्रभावात्मा जगत्कालस्थालो लोकहितस्तरुः सारंगो नवचक्रांगः केतुमाली सभावनः भूतालयो भूतपतिः अहोरात्रमनिन्दितः वाहिता सर्वभूतानां निलयश्च विभुर्भुवः अमोघः संयतो यश्वो भोजनः प्राणधारणः धृतिर्मानमतिमान् दक्षः सकृतिश्च युगाधिपः गोपालिर्गोपतिर्ग्रामो गोचर्म वसनो हरिः हिरण्यबाहुश्चरथा गुहापालः प्रवेशिनां प्रकृष्टानिर्महाहर्षो जितकामो जितेन्द्रियः गान्धारश्च सुवासश्च तपः सक्तो रतिर्नरः महागीतो महानृत्यो ह्यप्सरो गणसेवितः महाकेतुर्महाधातुर्नैकसानु चरश्चलः अवेदनीय आदेशः सर्वगन्ध सुखावः तोरणस्तारणो वातः परिधीपतिखेचरः संयोगो वर्धनो वृद्धो अनुवृद्धो गुणाधिकः नित्य आत्मसहायश्च देवासुरपतिः पतिः युक्तश्च युक्तबाहुश्च देवो दिवि सुपर्वणः आषाढश्च सुषाढश्च ध्रुवोऽथ हरिणो हरः वपुरा वर्तमानेभ्यो वसुश्रेष्ठो महापतः शिरोहारी विमर्शश्च सर्वलक्षणलक्षितः अलक्ष्यश्च रथयोगी च सर्वयोगी महाबलः समाम्नायो समाम्नायस्तीर्थदेवो महारथः निर्जीवो जीवनो मन्त्रः शुभाक्षो बहुकर्कशः रत्नप्रभूतो रत्नांगो महार्णवनिपानवित् मूलं विशालो हृमृतो व्यक्ताव्यक्तस्तपो निधिः आरोहणोऽधिरोहश्च शीलधारी महायशः सेनाकल्पो महाकल्पो योगो युगकरो हरिः युगरूपो महारूपो महानागहनो वधः न्यायनिर्वपणः पादः पण्डितो ह्यचलोपमः बहुमालो महामालः शशिहरसुलोचनः विस्तारो लवलः कूपस्त्रिगुः समलोदयः त्रिलोचनो विषण्णाङ्गो मणिविद्धो जटादरः बिन्दुर्विसर्गः सुमुखः शरः शरवायुधः सः निवेदनः सुखाजातः सुगन्धारो महाधनुः
गन्धपाली च भगवान् उत्थानः सर्वकर्मणां मन्थानो बहुलो वायुः सकलः सर्वलोचनः तलस्थालः करस्थाली ऊर्ध्वसंहननो महाछत्रं सुच्छत्रो विख्यातो लोकः सर्वाश्रयः क्रमः मुण्डो विरूपो विकृतो दण्डी कुण्डी विकुर्वणः हरियक्षककुभो वज्रो शतजिह्वः सहस्रपात् सहस्रमूर्धा देवेन्द्रः सर्वदेवमयो गुरुः सहस्रबाहुः सर्वाङ्गः शरण्यः सर्वलोककृत पवित्रं त्रिककुन्मन्त्रः कनिष्ठः कृष्णपिङ्गलः ब्रह्मदण्डनिर्माता शतग्निपाशशक्तिमान् पद्मगर्भो महागर्भो ब्रह्मगर्भो जलोद्भवः कवस्तिर्ब्रह्मकितब्रह्मी ब्रह्मविद् ब्राह्मणो गतिः अनन्तरूपो नैकात्मा दिग्मतेजः स्वयंभुवः ऊर्ध्वगात्मा पशुपतिर्वातर्भामनोजवः चन्दनी पद्मनालाग्रः सुरभ्युत्तरणो नरः कर्णिकार महासृग्वी नीलमौलिः पिनाकधृद् उमापतिरुमाकान्तो जाह्नवी दृगुमाधवः वरो वराहो वरदो वरेण्यः सुमहास्वनः महाप्रसादो रमणः शत्रुः श्वेतपिङ्गलः पीतात्मा परमात्मा च प्रयतात्मा प्रधानहृत् सर्वपार्श्वमुखस्त्र्यक्षो धर्मसाधारणो वरः चराचरात्मा सूक्ष्मात्मा अमृतो गोविशेश्वरः साध्यर्षिरवसुरादित्यो विवस्वान् सवितामृतः व्यासः सर्गासु संक्षेपो विस्तरः पर्ययो नरः ऋतुः संवत्सरो मासः पक्षः संख्या समापनः कलाकाष्ठा लवा मात्रा मुहूर्ताः क्षिपाः क्षणाः विश्वक्षेत्रं प्रजाबीजं लिङ्गमाद्यस्तु निर्गमः सुरसद्व्यक्तमव्यक्तं पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं निर्वाणं ह्लादनश्चैव ब्रह्मलोकः परागतिः देवासुरनिर्माता देवासुरपरायणः देवासुरगुरुदेवो देवासुरनमस्कृतः देवासुरमहामात्रो देवासुरगणाश्रयः देवासुरगणाध्यक्षो देवासुरगणाग्रणीः देवातिदेवो देवर्षिर्देवासुरवरप्रदः देवासुरेश्वरो विश्वो देवासुरमहेश्वरः सर्वदेवमयो चिन्त्यो देवतात्मात्मसम्भवः उद्भित्रिविक्रमो वैद्यो विरजो नीरजोमरः ईड्यो हस्तीश्वरो व्याघ्रो देवसिंहो नरर्षभः विबुधोऽग्रवरः सूक्ष्मः सर्वदेवस्तपोमयः सुयुक्तः शोभनो वज्री प्रासाना प्रभुवोऽव्ययः गुहकान्तो निजः सर्गः पवित्रं सर्वपावनः शृङ्गे शृङ्गप्रियो बभ्रूराजराजो निरामयः अभिरामः सुरगणो विरामः सर्वसाधनः ललाटाक्षो विश्वदेवो हरिणो ब्रह्मवर्चसः स्थावराणां पतिश्चैव नियमेन्द्रियवर्धनः सिद्धार्थः सिद्धभूतार्थे चिन्त्यः सत्यव्रतः शुचिः व्रताधिपः परं ब्रह्म भक्तानां परमागतिः विमुक्तो मुक्ततेजाश्च श्रीमान् श्रीवर्धनो जगत् इति श्री शिवसहस्रनामस्तोत्रम् श्रीशिवार्पणमस्तु। हरिः ओम तत्सत् हरिः ओम तत्सत् हरिः ओम तत्सत्।